श्रीसूर्यद्वादशनामस्तोत्रम्। ॐ सुं सूर्याय नमः। आदित्यः प्रथमं नाम, द्वितीयं तु दिवाकरः, तृतीयं भास्करः प्रोक्तं, चतुर्थं तु प्रभाकरः, पञ्चमं तु सहस्रांशु, षष्ठं त्रैलोक्यलोचनः, सप्तमं हरिदस्वश्च, अष्टमं च विभावसुः, नवमं दिनकरं प्रोक्तो, दशमं द्वादशात्मकः, एकादशं त्रयोमूर्तिः, द्वादशं सूर्य एव च। ॐ श्रीसूर्यद्वादशनामस्तोत्रम्। ॐ सुं सूर्याय नमः। आदित्यः प्रथमं नाम, द्वितीयं तु दिवाकरः, तृतीयं भास्करः प्रोक्तं, चतुर्थं तु प्रभाकरः, पञ्चमं तु सहस्रांशु, षष्ठं त्रैलोक्यलोचनः, सप्तमं हरिदस्वश्च, अष्टमं च विभावसुः, नवमं दिनकरं प्रोक्तो, दशमं द्वादशात्मकः, एकादशं त्रयोमूर्तिः, द्वादशं सूर्य एव च। ॐ श्रीसूर्यद्वादशनामस्तोत्रम्। ॐ सुं सूर्याय नमः। आदित्यः प्रथमं नाम, द्वितीयं तु दिवाकरः, तृतीयं भास्करः प्रोक्तं, चतुर्थं तु प्रभाकरः, पञ्चमं तु सहस्रांशु, षष्ठं त्रैलोक्यलोचनः, सप्तमं हरिदस्वश्च, अष्टमं च विभावसुः, नवमं दिनकरं प्रोक्तो, दशमं द्वादशात्मकः, एकादशं त्रयोमूर्तिः, द्वादशं सूर्य एव च। ॐ श्रीसूर्यद्वादशनामस्तोत्रम्। ॐ सुं सूर्याय नमः। आदित्यः प्रथमं नाम, द्वितीयं तु दिवाकरः, तृतीयं भास्करः प्रोक्तं, चतुर्थं तु प्रभाकरः, पञ्चमं तु सहस्रांशु, षष्ठं त्रैलोक्यलोचनः, सप्तमं हरिदस्वश्च, अष्टमं च विभावसुः, नवमं दिनकरं प्रोक्तो, दशमं द्वादशात्मकः, एकादशं त्रयोमूर्तिः, द्वादशं सूर्य एव च। ॐ श्रीसूर्यद्वादशनामस्तोत्रम्। ॐ सुं सूर्याय नमः। आदित्यः प्रथमं नाम, द्वितीयं तु दिवाकरः, तृतीयं भास्करः प्रोक्तं, चतुर्थं तु प्रभाकरः, पञ्चमं तु सहस्रांशु, षष्ठं त्रैलोक्यलोचनः, सप्तमं हरिदस्वश्च, अष्टमं च विभावसुः, नवमं दिनकरं प्रोक्तो, दशमं द्वादशात्मकः, एकादशं त्रयोमूर्तिः, द्वादशं सूर्य एव च। ॐ श्रीसूर्यद्वादशनामस्तोत्रम्। ॐ सुं सूर्याय नमः। आदित्यः प्रथमं नाम, द्वितीयं तु दिवाकरः, तृतीयं भास्करः प्रोक्तं, चतुर्थं तु प्रभाकरः, पञ्चमं तु सहस्रांशु, षष्ठं त्रैलोक्यलोचनः, सप्तमं हरिदस्वश्च, अष्टमं च विभावसुः, नवमं दिनकरं प्रोक्तो, दशमं द्वादशात्मकः, एकादशं त्रयोमूर्तिः, द्वादशं सूर्य एव च। ॐ श्रीसूर्यद्वादशनामस्तोत्रम्। ॐ सुं सूर्याय नमः। आदित्यः प्रथमं नाम, द्वितीयं तु दिवाकरः, तृतीयं भास्करः प्रोक्तं चतुर्थं तु प्रभाकरः। पञ्चमं तु सहस्रांशु षष्ठं त्रैलोक्यलोचनः। सप्तमं हरिदस्वश्च अष्टमं च विभावसुः। नवमं दिनकरं प्रोक्तो दशमं द्वादशात्मकः। एकादशं त्रयो मूर्तिः द्वादशं सूर्य एव च। ॐ श्रीसूर्यद्वादशनामस्तोत्रम्। ॐ सुं सूर्याय नमः। आदित्यः प्रथमं नाम द्वितीयं तु दिवाकरः। तृतीयं भास्करः प्रोक्तं चतुर्थं तु प्रभाकरः। पञ्चमं तु सहस्रांशु षष्ठं त्रैलोक्यलोचनः। सप्तमं हरिदस्वश्च अष्टमं च विभावसुः। नवमं दिनकरं प्रोक्तो दशमं द्वादशात्मकः। एकादशं त्रयो मूर्तिः द्वादशं सूर्य एव च। ॐ श्रीसूर्यद्वादशनामस्तोत्रम्। ॐ सुं सूर्याय नमः। आदित्यः प्रथमं नाम द्वितीयं तु दिवाकरः। तृतीयं भास्करः प्रोक्तं चतुर्थं तु प्रभाकरः। पञ्चमं तु सहस्रांशु षष्ठं त्रैलोक्यलोचनः। सप्तमं हरिदस्वश्च अष्टमं च विभावसुः। नवमं दिनकरं प्रोक्तो दशमं द्वादशात्मकः। एकादशं त्रयो मूर्तिः द्वादशं सूर्य एव च। ॐ श्रीसूर्यद्वादशनामस्तोत्रम्। ॐ सुं सूर्याय नमः। आदित्यः प्रथमं नाम द्वितीयं तु दिवाकरः। तृतीयं भास्करः प्रोक्तं चतुर्थं तु प्रभाकरः। पञ्चमं तु सहस्रांशु षष्ठं त्रैलोक्यलोचनः। सप्तमं हरिदस्वश्च अष्टमं च विभावसुः। नवमं दिनकरं प्रोक्तो दशमं द्वादशात्मकः। एकादशं त्रयो मूर्तिः द्वादशं सूर्य एव च। ॐ श्रीसूर्यद्वादशनामस्तोत्रम्। ॐ सुं सूर्याय नमः। आदित्यः प्रथमं नाम द्वितीयं तु दिवाकरः। तृतीयं भास्करः प्रोक्तं चतुर्थं तु प्रभाकरः। पञ्चमं तु सहस्रांशु षष्ठं त्रैलोक्यलोचनः। सप्तमं हरिदस्वश्च अष्टमं च विभावसुः। नवमं दिनकरं प्रोक्तो दशमं द्वादशात्मकः। एकादशं त्रयो मूर्तिः द्वादशं सूर्य एव च।